नमो नमः। केंद्रीय संस्कृत विश्वविद्यालयः तस्य एतत् अनौपचारिक संस्कृत शिक्षण केंद्रम्। एतस्य संस्कृत भाषा प्रमाणपत्रीय पाठ्यक्रमवर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। संस्कृत भाषा प्रमाणपत्रीय पाठ्यक्रमे वयं गतवर्गे किं पठितवन्तः स्मरन्ति वा? चतुर्दशपाठः लोट् लकारे। चतुर्दशपाठ उपदेशः। सुन्दरं। वाक्यविस्तरः पुस्तकस्य चतुर्दशं पाठं पठितवन्तः। उपदेशः पाठस्य नाम अस्ति। पाठ्यबिन्दुः अस्ति लोट् लकारः। अद्य वयम् अग्रे किञ्चित् पठामः। भवन्तः सिद्धाः सन्ति पठितुम्? इस लोट लकार को हमने वाक्य व्यवहार पुस्तक में भी पढ़ा है। वयं वाक्य व्यवहार पुस्तके अपि पठितवन्तः। अत्र अत्र अपि वयं पठामः। वाक्य व्यवहार पुस्तके पठितवन्तः, वाक्य विस्तार पुस्तके अपि चतुर्दशे पाठे पठितवन्तः। अस्तु, वर्तमानकालः। अद्य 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 कः वासरः अस्ति? गुरुवासरः अस्ति। अद्य गुरुवासरः अस्ति। सोमवासरः, मंगलवासरः, बुधवासरः, गुरुवासरः। अद्य गुरुवासरः अस्ति। अद्य गुरुवासरः अस्ति। शुक्रवासरः शुक्रवासरः श्वः शुक्रवासरः अस्ति। श्वः शुक्रवासरः। म्यूट कृपया। अद्य गुरुवासरः अस्ति। श्वः श्वः शुक्रवासरः श्वः शुक्रवासरः। परश्वः अद्य श्वः परश्वः। गुरुवासरः शुक्रवासरः शनिवासरः। परश्वः शनिवासरः। अद्य गुरुवासरः श्वः शुक्रवासरः परश्वः शनिवासरः। अद्य श्वः परश्वः गुरुवासरः शुक्रवासरः शनिवासरः। रविवासरः परश्वः शनिवासरः प्रपरश्वः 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 शनिवासरः। अधुना वदन्तु, अद्य कः वासरः? गुरुवासरः। कदा गुरुवासरः? अद्य गुरुवासरः। श्वः कः वासरः? श्वः शुक्रवासरः। कदा शुक्रवासरः? श्वः शुक्रवासरः। परश्वः परश्वः शनिवासरः। सुंदरम। परश्वः कः वासरः? परश्वः शनिवासरः। प्रपरश्वः कः वासरः? सुंदरम, बहु उत्तमं। म्यूट कुर्वन्तु। वदन्तु सर्वे, किन्तु म्यूट कृत्वा। अद्य श्वः परश्वः। अद्य श्वः परश्वः
प्रपरश्वः प्रपरश्वः अद्य श्वः परश्वः प्रपरश्वः परश्वः कः वासरः परश्वः शनिवासरः। सुंदरम। अद्य गुरुवासरः श्वः शुक्रवासरः परश्वः शनिवासरः प्रपरश्वः कः वासरः प्रपरश्वः रविवासरः कदा रविवासरः कदा शनिवासरः परश्वः शनिवासरः कदा शुक्रवासरः कदा गुरुवासरः अद्य गुरुवासरः। सुंदर। अद्य गुरुवासरः ह्यः गुरुवासरः बुधवासरः अद्य गुरुवासरः ह्यः बुधवासरः कदा बुधवासरः ह्यः बुधवासरः कदा बुधवासरः ह्यः बुधवासरः अद्य गुरुवासरः ह्यः बुधवासरः परह्यः मंगलवासरः परह्यः मंगलवासरः कदा मंगलवासरः अद्य गुरुवासरः ह्यः बुधवासरः परह्यः मंगलवासरः कदा मंगलवासरः परह्यः मंगलवासरः कदा मंगलवासरः प्रपरह्यः प्रपरह्यः सोमवासरः कदा सोमवासरः प्रपरह्यः सोमवासरः कदा सोमवासरः प्रपरह्यः सोमवासरः मंगलवासरः कदा परह्यः मंगलवासरः रविवासरः कदा रविवासरः कदा प्रपरश्वः रविवासरः सोमवासरः कदा प्रपरह्यः सोमवासरः। सुंदरम्। मंगलवासरः कदा परह्यः मंगलवासरः शनिवासरः कदा परह्यः मंगलवासरः परश्वः शनिवासरः परश्वः बुधवासरः कदा यः बुधवासरः शुक्रवासरः कदा श्वः शुक्रवासरः ह्यः बुधवासरः गुरुवासरः कदा अद्य गुरुवासरः समीचीनम्। एकवारम् अहं वाचयामि सर्वे माइक म्यूट कुर्वन्तु स्वस्थाने वदन्तु। अद्य ह्यः
परह्यः प्रपरह्यः प्रपरह्यः अद्य श्वः परश्वः प्रपरश्वः अद्य ह्यः परह्यः प्रपरह्यः। स्पष्टम्? अस्तु। वासरः एवमेव दिनाङ्कः। अद्य कः दिनाङ्कः? षोडशदिनाङ्कः। पंचशत दिनाङ्कः। षोडशः षोडश दिनाङ्कः। दिनाङ्कः अद्य षोडश दिनाङ्कः। श्वः कः दिनाङ्कः? श्वः सप्तदश दिनाङ्कः श्वः सप्तदश। कदा सप्तदश दिनाङ्कः? श्वः श्वः सप्तदश दिनाङ्कः। श्वः सप्तदश दिनाङ्कः। कदा अष्टादश दिनाङ्कः? परश्वः अष्टादश दिनाङ्कः। कदा नवदश दिनाङ्कः? नवदश दिनाङ्कः। प्रपरश्वः नवदश दिनाङ्कः। षोडश दिनाङ्कः कदा? अद्य षोडशः दिनाङ्कः। अद्य षोडशः दिनाङ्कः। पंचदश दिनाङ्कः कदा? ह्यः पंचदश दिनाङ्कः। चतुर्दश दिनाङ्कः कदा? परह्यः अथवा प्रपरह्यः? चतुर्दश दिनाङ्कः। ह्यः पंचदश दिनाङ्कः परह्यः चतुर्दश दिनाङ्कः। समीचीनं। त्रयोदश दिनाङ्कः कदा? त्रयोदश दिनाङ्कः। प्रपरह्यः त्रयोदश दिनाङ्कः। समीचीनम्। एकम् एकं वाक्यं वक्तुं शक्नुमः? अद्य श्वः परश्वः। वदन्तु। अद्य गुरुवासरः, सोमवासरः, परश्वः मंगलवासरः, प्रपरश्वः बुधवासरः। अद्य रविवासरः, ह्यः शनिवासरः, परह्यः शुक्रवासरः, प्रपरह्यः गुरुवासरः। अद्य संस्कृत वर्गः अस्ति। सुन्दरं, बहु उत्तमम्। इतोपि वाक्यानि? अद्य 31 दिनाङ्कः अस्ति। श्वः 1 दिनाङ्कः अस्ति। परश्वः 2 दिनाङ्कः अस्ति। प्रपरश्वः 3 दिनाङ्कः अस्ति। समीचीनं। ह्यः 30 दिनाङ्कः अस्ति। सुन्दरम्। परह्यः 29 दिनाङ्कः अस्ति। प्रपरश्वः 28 दिनाङ्कः अस्ति। Am I right? हाँ, उत्तमम्। सुन्दरं, बहु उत्तमम्। अस्तु, अद्य वयम् अस्तु हाँ वदामि। अस्तु, वाक्यव्यवहारः पुस्तकं पश्यामः। एतस्य विशेष अभ्यासार्थं वाक्यव्यवहारः पुस्तकं पश्यामः। पृष्ठसङ्ख्या 14 अधिकं 200। पृष्ठसङ्ख्या 14 अधिकं 200।
अद्य श्वः परश्वः प्रपरश्वः। पश्यन्तु अत्र कोष्ठकम् अस्ति, अत्र आगच्छामः मध्ये, पृष्ठस्य मध्यभागे। अद्य 15 दिनाङ्कः, डिसेम्बर् मासस्य 15 दिनाङ्कः, 1+2 वर्ष 2001, 15 डिसेम्बर् 2001। अद्य 15 दिनाङ्कः, अद्य शनिवासरः, अद्य मार्गशीर्ष मास, यथा जनवरी फरवरी मासाः सन्ति एवम् एव अस्माकं संस्कृतमासाः अपि सन्ति, हिंदी भारतीय मासाः अपि सन्ति। मार्गशीर्षमासः चैत्र वैशाखः ज्येष्ठः आषाढः कार्तिकः मार्गशीर्षः, एवं एते 12 मासाः सन्ति। मार्गशीर्षमासः आङ्ग्लमासः भवति, अंग्रेजी मासः, तत्र 30 दिनानि 30, 31 एवं दिनानि भवन्ति, किन्तु कंटिन्यू भवन्ति। अस्माकं मासाः भवन्ति तत्र 15 दिनानि। चन्द्रस्य कला वर्धते तर्हि शुक्लपक्षः, चन्द्रस्य कला न्यूना भवति लघु भवति तर्हि कृष्णपक्षः। 15 दिनानां विभाजनं भवति, 15 दिनों का 2 डिवाइड किया हुआ है मास का। जब चंद्र धीरे धीरे बढ़ता है, छोटे से बड़ा होता है पूर्णिमा पर्यंत, उसको शुक्ल पक्ष कहते हैं। और जब वहां से चंद्र छोटा होने लगता है उसके बाद में तो प्रतिपदा से लेकर के 63 मतलब अमावस्या तक, 16 से 30 तक, इस तरह से चांद्रमास का विधान है। महीने तो मार्गशीर्ष मासः शुक्ल पक्ष, पहले के जो 15 दिन होते उसको शुक्ल पक्ष और बाद वाले जो है उनको कृष्ण पक्ष ऐसा कहा जाता है। सॉरी, कृष्ण शुक्ल पक्षस्य आरंभः। अद्य मार्गशीर्ष शुक्ल पक्षस्य आरंभः। अद्य किमस्ति? अद्य सर्वकारीय कार्यालयाः, शासकीय कार्यालयः, शासकीय कार्यालयेषु अवकाशः, सर्वकारीय कार्यालयेषु अवकाशः। अद्य अद्य कः वासरः? अद्य गुरुवासरः। पुस्तकं पश्यतु, पुस्तकम्। अद्य शनिवासरः। अद्य शनिवासरः। अद्य कः दिनाङ्कः? अद्य 15 दिनाङ्कः। अद्य कस्य आरम्भः? अद्य मार्गशीर्षस्य आरम्भः। सुन्दर। अद्य कुत्र अवकाशः? अद्य कार्यालयेषु अवकाशः। सुन्दरम्। अद्य सर्वकारीय कार्यालयेषु अवकाशः, अवकाशः। सम्यक्। मंथ को कैसे दिखाते हैं? जी, मंथ को, दिसंबर को कैसे बोलते हैं? अद्य डिसेम्बर् मासस्य 15 दिनाङ्कः। ओके, अस्तु। तो मुझे पेज नंबर नहीं मिल रहा है। किनको नहीं मिल रहा पेज? 214। 14+200। अस्तु। अद्य श्वः परश्वः। श्वः कः दिनाङ्कः? स्वः 16 दिनाङ्कः। श्वः कः वासरः? रविवासरः। श्वः कः विशेषः? सर्वत्र अवकाशः। हाँ, श्वः रविवासरः, अद्य अवकाशः, श्वः अपि सर्वत्र अवकाशः। सर्वत्र अवकाशः। श्वः का तिथिः? द्वितीया तिथिः।
सुन्दरम्। अद्य श्वः परश्वः परश्वः कः दिनाङ्कः? सप्तदशदिनाङ्कः। सुन्दरं। परश्वः 17 दिनाङ्कः। परश्वः का तिथिः? तृतीया तिथिः। परश्वः कः वासरः? सोमवासरः। परश्वः सोमवासरः। परश्वः कः उत्सवः? उत्सवः। ईद उल फितर मुस्लिम बांधवानां अवकाश पर्व उत्सवः। अतः ह्यः अवकाशः, अद्य अवकाशः, श्वः अवकाशः। अद्य अवकाशः, श्वः अवकाशः, परश्वः अपि कार्यालयेषु अवकाशः भविष्यति। अद्य श्वः परश्वः प्रपरश्वः। प्रपरश्वः कः दिनाङ्कः? प्रपरश्वः 18 दिनाङ्कः। प्रपरश्वः का तिथिः? चतुर्थी तिथिः। प्रपरश्वः कः वासरः? कदा 18 दिनाङ्कः? दिनाङ्कः। कदा चतुर्थी तिथिः? चतुर्थी तिथिः। कदा मंगलवासरः? मंगलवासरः। कदा सर्वे कार्यालयं गमिष्यन्ति? सर्वे कार्यालयं गमिष्यन्ति। कदा सर्वे कार्याणि करिष्यन्ति? सर्वे कार्याणि करिष्यन्ति। कदा मम जन्मदिवसः? मम इत्युक्ते लेखकस्य। कदा लेखकस्य जन्मदिवसः? प्रपरश्वः भवान् मम गृहम् अवश्यम् आगच्छतु। प्रपरश्वः मम जन्मदिवसः। प्रपरश्वः मम गृहम् आगच्छतु। सुन्दर। कदा ईद उल फितर उत्सवः? कदा 17 दिनाङ्कः? कदा तृतीया तिथिः? कदा द्वितीया तिथिः? कदा प्रतिपद तिथिः? अद्य प्रतिपद तिथिः अथवा अद्य प्रतिपदा तिथिः। अद्य प्रतिपदा तिथिः। अमावास्या तिथिः कदा? अद्य 15 दिनाङ्कः। 14 दिनाङ्कः कदा? दिनाङ्कः। कदा शुक्रवासरः? सुन्दर। अद्य शनिवासरः अस्ति। ह्यः शुक्रवासरः आसीत्। अस्ति आसीत्। अद्य 15 दिनाङ्कः अस्ति। ह्यः 14 दिनाङ्कः आसीत्। अद्य प्रतिपदा तिथिः अस्ति। ह्यः अमावास्या तिथिः आसीत्। अद्य मार्गशीर्ष मासस्य आरम्भः अस्ति। ह्यः कृष्णपक्षस्य समापनम् आसीत्। कार्तिक मासस्य समापनम् आसीत् अथवा मार्गशीर्ष मासस्य
कृष्णपक्षस्य समापनम् आसीत्। अस्तु, अद्य अस्ति, ह्यः आसीत्। आसीत् के बारे में हम यहाँ पीछे नवमः पाठः दशमः पाठः नवमे पाठे पठितवन्तः, स्मरन्ति खलु? ह्यः 14 दिनाङ्कः आसीत्। परह्यः कः दिनाङ्कः आसीत्? परह्य त्रयोदश दिनाङ्क त्रयोदश त्रयोदश दिनाङ्कः आसीत्। आसीत्। कदा 13 दिनाङ्कः आसीत्? आसीत्। कदा गुरुवासरः आसीत्? कदा अहं कार्यालयं प्रविष्टवान्? कार्यालयं प्रविष्टवान्। सुन्दर। ह्यः 14 दिनाङ्कः आसीत्। परह्यः 13 दिनाङ्कः आसीत्। कदा 12 दिनाङ्कः आसीत्? समीचीनं। स्पष्टं खलु सर्वेषाम्? अद्य, श्वः, परश्वः, प्रपरश्वः। प्रतिपदा किधर है सर? प्रतिपदा पहली तिथि को बोलते हैं प्रतिपदा। लिखा हुआ नहीं है इसलिए मैंने आपको बताया। प्रतिपदा पहली जो तिथि होती है उसको प्रतिपदा बोलते हैं। प्रतिपदा का मतलब शुरुआत, प्रारंभ। एकम। हाँ, पहली तिथि। अस्तु, अत्र पुस्तकम् अस्ति 14+200 पृष्ठसङ्ख्या। वयं पठामः। अग्रे वयं क्रियापदानि पठामः। तेषां क्रियापदानां परिचयार्थम् एषा भूमिका। पृष्ठ संख्या 15+200। अस्माकं देशस्य प्रधानमन्त्री कः अस्ति? अस्माकं देशस्य नरेन्द्र मोदी प्रधानमन्त्री अस्ति। अस्माकं देशस्य प्रधानमन्त्री मोदी महोदयः अस्ति। नरेन्द्र मोदी महोदयः अस्ति। सम्यक्। मोदी महोदयः अस्माकं देशस्य प्रधानमन्त्री अस्ति। मोदी महोदयात् पूर्वं अस्माकं देशस्य प्रधानमन्त्री कः आसीत्? मनमोहन सिंह अस्माकं प्रधानमन्त्री आसीत्। मोदी महोदयः प्रधानमन्त्री अस्ति। मनमोहन सिंह महोदयः प्रधानमन्त्री आसीत्। मोदी महोदयः प्रधानमन्त्री अस्ति। मोदी महोदयः मुख्यमन्त्री आसीत्। गुजरातस्य मुख्यमन्त्री आसीत्। अस्माकं देशस्य राष्ट्रपतिः कः अस्ति? अस्माकं देशस्य कोविंद अस्ति। रामनाथ कोविंद राष्ट्रपतिः। अस्माकं में मतलब क्या? हमारा, हमारे देश का। अस्माकं देशस्य राष्ट्रपतिः कोविंद महोदयः अस्ति। अस्माकं देशस्य प्रधानमन्त्री राष्ट्रपतिः कः आसीत्? अस्माकं देशात् राष्ट्रपतिः कोविंद आसीत्। कः आसीत्? अरे सॉरी गुरुजी, गलती हो गया। प्रणव मुखर्जी आसीत्। प्रणव मुखर्जी। अधुना कोविंद महोदयः राष्ट्रपतिः अस्ति। पूर्वं प्रणव मुखर्जी महोदयः राष्ट्रपतिः आसीत्। अधुना मोदी महोदयः प्रधानमन्त्री अस्ति। पूर्वं मनमोहन सिंह महोदय प्रधानमन्त्री
आसीत्। आसीत्। मोदी महोदयः अधुना प्रधानमन्त्री अस्ति। मोदी महोदयः पूर्वं मुख्यमंत्री आसीत्। अस्ति आसीत्। अद्य गुरुवासरः अस्ति। ह्यः शुक्रवासरः आसीत्। वृक्षः अस्ति। अंकुरः आसीत्। महात्मा बुद्धः योग अस्ति। महात्मा बुद्धः पूर्वं राजकुमारः आसीत्। महात्मा बुद्धः पूर्वं राजकुमारः आसीत्। किं किम् अस्ति, किं किम् आसीत् पुस्तकमाध्यमेन वयं पठामः। पंचदश अधिकं 200 पृष्ठसंख्या वाक्यव्यवहार पुस्तके बुद्धः। अस्तु, पृष्ठसंख्या 15 अधिकं 200। तृतीयः स्तबकः। तृतीयस्तबकस्य प्रारम्भः भवति। तृतीयः स्तबकः प्रथमः पाठः। विषयः भूतकालः लङ् लकारः। भूतकालः वर्तमानकालं पठितवन्तः, आज्ञार्थं पठितवन्तः। अधुना वयं पठामः भूतकालः। अस्तु, भूतकालः तत्र आसीत् इति प्रयोगः। आसीत् ध्यानेन पठन्तु। बुद्धः पूर्वं राजकुमारः आसीत्। वृद्धः पूर्वं युवकः आसीत्। बुद्धः पूर्वं राजकुमारः आसीत्। वृद्धः पूर्वं युवकः आसीत्। वृक्षः अस्ति। वृक्षः पूर्वं अंकुरः आसीत्। वृद्धः अस्ति। वृद्धः पूर्वं युवकः आसीत्। वृद्धः पूर्वं कः आसीत्? पूर्वं युवकः आसीत्। बुद्धः अस्ति। बुद्धः पूर्वं कः आसीत्? बुद्धः पूर्वं राजकुमारः आसीत्। वृक्षः अस्ति। वृक्षः पूर्वं कः आसीत्? अंकुरः आसीत्। इतोपि वाक्यानि सन्ति। अद्य 23 दिनाङ्कः अस्ति। गुरुवासरः अस्ति। अद्य कः वासरः अस्ति? गुरुवासरः अस्ति। 16 दिनाङ्कः। हाँ, ह्यः कः वासरः आसीत्? ह्यः बुधवासरः आसीत्। यः बुधवासरः आसीत्। ह्यः कः दिनाङ्कः आसीत्? 15 दिनाङ्कः आसीत्। सुंदर। सर कैसा बोला? 22 दिनांक आसीत्। अस्तु, एवमेव स्वयं वाक्यानि वक्तुं शक्नुमः। अद्य अस्ति, ह्यः आसीत्। आम्। बाल्यकाले अहं वदामि। आसम। अपने बारे में नहीं बोलना है, दूसरे के बारे में। अस्ति आसीत्। अहं वदामि। अद्य नर्तकी अस्ति। सर्वे न। अद्य नर्तकी अस्ति। महोदय वदतु। बालिका अस्ति आसीत्। पूर्वं बालिका आसीत्। सुन्दरं। जागृति महोदय वदतु। वंशः पूर्वं छात्रः आसीत्। अधुना ऑफिसर अस्ति। ऑफिसर को क्या बोलेंगे सर? अधिकारी अस्ति। अधुना अधिकारी अस्ति। सुन्दरं। मीना रावल, मीना महोदय। अध्यापकः अस्ति। पूर्व छात्र आसीत्। सुन्दरम्। अध्यापकः अस्ति। छात्रः आसीत्।
इतोपि कः वदति वाक्यानि? अहं वदामि आचार्य। एकक्षणं। मार्या महोदया वदतु। अद्य जननी अस्ति, पूर्वं बालिका आसीत्। सुंदर। अद्य जननी अस्ति, पूर्वं बालिका आसीत्। मंजुला महोदय स्वागतम्। जी आचार्य। अद्य आम्रफल परिपक्व अस्ति, पूर्वम् आम्रफल अपरिपक्व आसीत्। अपक्वम् आसीत्। सुन्दरं, बहु उत्तमम्। अन्यः कः वदति वाक्यानि? अहं वदामि। अद्य भवनम् अस्ति, पूर्व वनम् आसीत्। सुन्दरं। 2022 कथम वदन्ति? 22 को कहते हैं द्वाविंशति। छोटी संख्या पहले लेनी है। द्वाविंशति अधिकम द्विसहस्रम। 22 के लिए द्वाविंशति और अधिक बड़ी संख्या बाद में अधिक लगा करके अधिकम 2000 को कहते हैं द्विसहस्रम। द्वाविंशति अधिकम द्विसहस्रम। हाँ, अस्तु। अन्यः कः वदति वाक्यं? नेहा छाया। आमां वदतु। स्वागतम्। श्रिया। वृद्धः अस्ति, युवकः आसीत्। सुन्दरं, बहु उत्तमम्। इतोपि वाक्यानि? जनकः अस्ति, बालकः आसीत्। सुन्दरं, बहु उत्तमम्। अनन्या अहं वदामि आचार्य। अहं वदामि। स्वागतम्। अद्य अहं वडोदरानगरे अस्ति, ह्यः अहम् अहमदाबाद नगरे आसीत्। अहम् अस्मि, अहम् आसम्। अधुना अन्यस्य विषये। सः वडोदरानगरे अस्ति, भवती वडोदरानगरे अस्ति, अहमदाबाद नगरे आसीत्। सुन्दर। विपिन महोदय। वृक्षः अस्ति, पादपः आसीत्। सुन्दरं। श्रीमान अम्बरीश महोदय। अहं बालिका अस्मि। अद्य शिक्षकः अस्ति, पूर्वः छात्रः आसीत्। सुन्दरं, बहु। श्रीमान शिरीष महोदय। अद्य सायंकालम् आसीत्। सुबह का क्या? प्रातः कालः। प्रातः। अधुना सायंकाल। अधुना सायंकालम् आसीत्। अस्ति। प्रातः कालः आसीत्। सुन्दरं, बहु। श्रीमान संजय महोदय। हाँ, वदतु। प्रीति महोदय वदतु। अद्य पुष्पम् अस्ति, यः कलिका आसीत्। सुन्दरम्। अस्ति, आसीत् स्पष्टं खलु? हाँ, अग्रे पठामः किञ्चित् पुस्तकस्य आधारेण। पुस्तकं पश्यामः। हाँ, वदतु। अस्तु। पृष्ठसंख्या 16 अधिकं 200। पाठ्यबिन्दुः अस् तथा भू। अस् क्रियापदम अस्ति, भू क्रियापदम। अस और भू दोनों समान से क्रियापद है। अस का मतलब है और भू का मतलब है होता है। इतना फर्क है दोनों में, है और होता है। सूचना ध्यानेन पठन्तु। एकं चित्रम् अस्ति, वृद्धः अस्ति। चित्रम् अस्ति, वृद्धः अस्ति। वृद्धः चिन्तयति, वृद्धः चिन्तनं करोति। वृद्धः किं किं चिन्तयति? क्रमशः। अहं वृद्धः अस्मि, अहं वृद्धः अस्मि। अहं छात्रः आसम्, अहं वृद्धः अस्मि, छात्रः आसम्। अहं पाठं पठामि,
अहम पाठम अपठम, अपठम भूतकाल। अहम छात्रः आसम, अहम अपठम। दशमी कक्षा, द्वादशी कक्षा, अनन्तरं स्नातकः, अहम स्नातकः अभवम्। अहम छात्रः आसम, विद्यालये अपठम, महाविद्यालये अपठम, अनन्तरं स्नातकः अभवम्, स्नातकः अभवम्, स्नातकः अभवम्, अनन्तरम् अध्यापकः अभवम्। स्नातकः पठति, अध्यापकः पाठयति। अपठम स्नातकः अभवम्, अध्यापकः अभवम् अपाठयम्। अध्यापकः पाठयति, अहम् अपाठयम्, अहम् अपाठयम्। अनन्तरं सेवानिवृत्तः अभवम्, सेवानिवृत्तः अभवम्। अनन्तरं जननायकः, लोकनायकः, जननायकः अभवम्। अनन्तरं लेखनकार्यं कृतवान्, लेखनम् अकरवम्, लेखकः अभवम्, पुस्तकानि अलिखम्। वृद्धः स्वस्य जीवनचरितं, जीवनचर्यां वदति, चिन्तयति। वृद्धः किं किम् अकरोत्। अस्तु, अग्रे रिक्तस्थानानि पूरयन्तु। अद्य अस्ति, ह्यः आसीत्, अद्य अस्ति, ह्यः आसीत्। एकम् एकं वाक्यम् अहं नाम स्वीकरोमि। जाई पंडित, जाई महोदय। अद्य रविवासरः अस्ति, वाक्यं पठतु। अद्य रविवासरः अस्ति, ह्यः शनिवासरः आसीत्। केतन महोदय, हाँ पठतु, पूर्णं करोतु अग्रिमं वाक्यम्। अद्य शनिवासरः अस्ति, ह्यः शुक्रवासरः आसीत्। सुन्दरम्। अग्रिमं वाक्यं केतन महोदय। अद्य शुक्रवासरः अस्ति, ह्यः गुरुवासरः आसीत्। सुन्दरम्। अग्रिमं वाक्यं मीनल महोदय। अद्य गुरुवासरः अस्ति, ह्यः बुधवासरः सुन्दरम्। आसीत्। मयूरी महोदय, अग्रिमं वाक्यम्। अद्य गुरुवासरः अस्ति, ह्यः बुधवासरः आसीत्। एतत् वाक्यम् उक्तवती, बोल दिया। अग्रिमं वाक्यं, पञ्चमं वाक्यं। पञ्चमम्। अद्य बुधवासरः अस्ति, ह्यः मङ्गलवासरः आसीत्। सुन्दरं, बहु उत्तमं। मेधा महोदय, अग्रिमं वाक्यम्। अद्य मङ्गलवासरः अस्ति, ह्यः सोमवासरः आसीत्। सुन्दरं। पूजा महोदय, अग्रिमं वाक्यम्। अद्य सोमवासरः अस्ति, ह्यः रविवासरः आसीत्। सुन्दरम्। अस्ति, आसीत्। अग्रे अभ्यासः अस्ति। अधुना अंकुरः अस्ति, अंकुरः अधुना वृक्षः अस्ति। अंकुरः पूर्वम् अंकुरः, अधुना वृक्षः। अंकुरः अधुना वृक्षः अस्ति। अस्ति अथवा आसीत् उचितं क्रियापदं स्वीकृत्य वाक्यपूर्तिं कुर्वन्तु। मनीषा मिस्त्री महोदय। द्वितीयं वाक्यं युवकः। युवकः पूर्वं बालकः आसीत्। तृतीयं वाक्यं वाल्मीकि पूर्वव्याघ्रः अस्ति। वाल्मीकिः पूर्वम् आसीत्। व्याघ्रः। वाल्मीकिः व्याधः आसीत्। व्याघ्रः और व्याधः में फर्क है, पता है ना?
हाँ पता है, कितना फर्क है? बहुत फर्क है। चूहे और बिल्ली में जितना फर्क होता है। हाँ। व्याघ्र का शिकार करता है व्याधः। समीचीनम्, उत्तमम्। प्रवीणा महोदय। गंगा नदी भारत देशे आसीत्। आसीत्। नो, अस्ति। हाँ, गंगा नदी भारत देशे अस्ति। पूर्वा महोदय, अग्रिमं वाक्यम्। सुभाष चंद्र बोस देशभक्त आसीत्। सुंदरम। साई महोदय, अग्रिमं वाक्यम्। रश्मि महोदय, रश्मि पटेल। आम्, विश्वनाथ मन्दिरं वाराणस्याम् अस्ति। सुंदरम। सरिते, भवती वदति अग्रिमं वाक्यम्। पुष्पं पूर्वं कलिका पुष्पं पूर्वं कलिका आसीत्। सुंदरम। श्रीमान संजय महोदय वदति अथवा लिखति? विवेकानन्दस्य नाम नरेंद्र इति अस्ति। अस्ति अथवा आसीत्। आसीत्। भूतकाल आसीत्। समीचीनम्। सोनल दीक्षित, हाँ वदतु। साई महोदय वदतु। बालकः इदानीं तरुणः अस्ति। सुंदरं, बहु उत्तमं। सोनल दीक्षित। पुष्पबेन ठक्कर, पुष्प महोदय। आम् आचार्य जी, वाराणसी उत्तर प्रदेशे अस्ति। उत्तर प्रदेश अस्ति। अस्तु। अस्ति आसीत् प्रयोगस्य भेदः स्पष्टः खलु? आम् आचार्य। आम् आचार्य। आचार्य। इदानीं का मतलब क्या होता है एग्जैक्टली? अधुना, अभी, इदानीम, अभी, NOW, नाउ, इस समय, नाउ। अस्तु। वृक्षः अस्ति, अंकुरः आसीत्। अधुना अस्ति, पूर्वम् आसीत्। पृष्ठ संख्या 18 अधिकं 200। 18 अधिकं 200। पाठ्यबिन्दुः आसीत्, आस्ताम्, आसन्। एकवचने आसीत्, वृक्षः आसीत्, वृक्षौ आस्ताम्, वृक्षाः आसन्। युवकः अस्ति, बालकः आसीत्। युवकौ स्तः, बालकौ आस्ताम्। युवकाः सन्ति, बालकाः आसन्। एकवचनं, द्विवचनं, बहुवचनम्। उदाहरणानुगुणं सूचना अस्ति। उदाहरणानुगुणं भूतकालरूपाणि लिखन्तु। अस्तु, अहं नाम स्वीकरोमि। एकम् एकं वाक्यं वदन्तु। स्वाति देसाई, स्वाति महोदय। श्रीमान शिरीष महोदय। स्वागतम्। वृक्षः अस्ति, अंकुरः आसीत्। सुंदर। आप ऐसा बोल सकते इस वाक्य को, अधुना शब्द सबके आगे लगाना है और उधर पूर्वम। अधुना वृक्षः वृद्ध अस्ति, पूर्वम युवकः आसीत्। सुंदरम। इससे आपके मन में भी अर्थ स्पष्ट हो जाएगा। बहुत उत्तम। सोनल दीक्षित, सोनल महोदय। प्रीति महोदय। वदतु सोनल महोदय, द्वितीयं वाक्यम्। हाँ, अधुना वृद्धः अस्ति, पूर्वं युवकः आसीत्। समीचीनं, बहु सुन्दरं। स्वाति महोदय। हाँ महोदय। वदतु। तृतीयवाक्यम्। तृतीयवाक्यं, दरिद्रः अस्ति, धनिकाः आसीत्। चतुर्थम्।
पंडितः अस्ति मंदः आसीत्। अधुना पंडितः अस्ति पूर्वं मंदः आसीत्। अधुना पंडितः अस्ति पूर्वं पूर्वं पंडितः अस्ति न अधुना पंडितः अस्ति पूर्वं मंदः आसीत्। पूर्वं मंदः आसीत्। समीचीनम्। धन्यवादः। निर्मला महोदय। आम् आचार्य। अधुना शान्तः अस्ति पूर्वं क्रूरः आसीत्। सुंदरम। श्रीमान संदीप महोदय। वदतु। स्वागतम्। हेलो संदीप महोदय वदतु। स्वागतम्। हेलो महोदय। अधुना कृशः अस्ति पूर्व स्थूल आसीत्। सुंदर। कृशः यानी पतला, स्थूलः यानी मोटा। हाँ। अग्रे निरवी महोदय वदति वा वाक्यम्? द्विवचने वाक्यमस्ति। अहं वदामि। तिष्ठतु तिष्ठतु किञ्चित् तिष्ठतु। नेहा छाया। स्वागतम्। अधुना वृद्धौ स्तः पूर्वं बालकौ आस्ताम्। आस्ताम्। सुंदर। द्वितीयं वाक्यं। मैं बोलूं? निरवी महोदय वदतु। अधुना धनिकौ स्तः पूर्वं दरिद्रौ आस्ताम्। सुंदर। बहु उत्तम। सर एक प्रश्न था। जी पूछिए। ये पूर्वम यानी थोड़ी देर पहले ही किया? नहीं, पहले, अभी और पहले। वो थोड़ी देर पहले भी हो सकता है, बहुत पहले भी हो सकता है। अच्छा ठीक है। वर्तमान और भूतकाल, इतना फर्क है दोनों में। हाँ आस्ताम। ठीक है जी। नंदिता महोदय। आम् आचार्य। अग्रिमं वाक्यं। स्थूलौ स्तः क्षम्यताम्। अधुना स्थूलौ स्तः पूर्वं कृशौ आस्ताम्। समीचीनं। बहुत। मिनल महोदय। अधुना दुर्जनस्तः पूर्वं सज्जनो आसाम्। सुंदरम। बहुत। मीना रावल। अधुना सुन्दरौ स्तः पूर्वं कुरूपो आस्ताम्। मारिया महोदय। दशमं वाक्यम्। लता देसाई महोदय। दशमं वाक्यम्। आं गुरुजी। अधुना क्रूरौ स्तः पूर्वं शान्तौ आस्ताम्। सुंदरम। बहुत। बहुवचन। अधुना सन्ति पूर्वम आसन, बहुवचने। कृतिका महोदय। आम् आचार्य। अधुना श्वेतकेशाः सन्ति पूर्वं कृष्णकेशाः आसन्। सुंदरम। अग्रिमं वाक्यम्। अधुना दन्ताः न सन्ति पूर्वं दन्ताः आसन्। समीचीनं। बहु सुंदरम्। कोकिला महोदय। अग्रिमं वाक्यम्। अधुना फलानि पक्वानि सन्ति पूर्वं फलानि अपक्वानि आसन्। समीचीनं। बहु उत्तमम्। गीता महोदय। आम् आचार्य। स्वागतम्। अधुना नायकाः सन्ति पूर्वं नृपाः आसन्। सुंदरम। बहुत। नायकः नेता, लोकतंत्रम। नृपः राजा, राजतंत्रम। भास्कर महोदय स्वागतम्। श्रीमान भास्कर महोदय वदति वाक्यम्। मंजुला महोदय।
आम् आचार्य। स्वागतम्। अधुना यानानि सन्ति, पूर्वं शकटाः आसन्। यानानि इत्युक्ते किम्? मतलब वाहन। वाहन, बस, गाड़ी, बस, हाँ। अलग अलग व्हीकल, कार। शकटाः इत्युक्ते किम्? बैलगाड़ी, धुएं वाली गाड़ी ना गुरुजी? हाँ, घोड़े की गाड़ी, बैलगाड़ी, ये सब। अस्तु, समीचीनमस्ति। जागृति महोदय, अन्तिमं वाक्यम्, 18। राज्यानि 28 सन्ति, राज्यानि 25 आसन्। सुन्दरम्। अद्य वर्तमान काले कति राज्यानि सन्ति? कितने स्टेट हैं अभी? 29। 29। वन इज एक अलग किया ना सर, 29 है। एक अलग किया ना अभी, तेलंगाना और ये अलग किया ना। अधुना 29 राज्यानि सन्ति, पूर्वम् 28 आसन्। अस्ति, स्तः, सन्ति, आसीत्, इनके वाक्य स्वेच्छा से बनाने हो हमने अभ्यास किया था 9वें पाठ में। अभी विस्तार से नहीं ले रहा हूँ, पुस्तक के आधार पे ही चल रहा हूँ, किंतु अपने आसपास देखिए क्या क्या है और क्या क्या थे। उनको एक वचन, द्विवचन और बहुवचन में प्रथम पुरुषस्य क्रियापदानि सन्ति। अधुना मध्यम पुरुषे त्वं, अधुना त्वं नवम कक्षायाम् असि, पूर्वं त्वम् अष्टम कक्षायाम् आसीः। त्वम् असि, त्वम् आसीः। अधुना त्वं युवकः असि, पूर्वं त्वं बालकः आसीः। अहं नाम स्वीकरोमि एकमेकं, भवन्तः परिवर्तनं कृत्वा वदन्तु। मयूरी महोदय प्रारम्भं करोति। मध्यमपुरुषे त्वम् असि, त्वम् आसीः। अधुना पूर्वम्। अधुना त्वं नवमकक्षायाम् असि। नवम कक्षायाम्। नवमकक्षायाम् असि, पूर्वं त्वम् अष्टम कक्षायाम् आसीः। अधुना त्वं चतुरः असि, पूर्वं त्वं मूर्खः आसीः। सुन्दरम्। अग्रिमम् एकम् इतोपि वाक्यम्। अधुना त्वं प्रवीणः असि, पूर्वं त्वं मन्दः आसीः। सुन्दरम्। प्रवीणः चतुरः पर्यायवाची, मूर्खः मन्दः पर्यायवाची। हाँ, अनन्या महोदय अग्रिमं वाक्यम्। अधुना युवां स्वस्थस्थः, पूर्वं युवां रुग्णौ आस्तम्। सुन्दरम्। अधुना युवां स्वस्थौ स्तः, पूर्वं युवां रुग्णौ आस्तम्। अधुना युवां, पर्याप्तम्। एतत् वाक्यम् एकवचने वदति वा? आम् आचार्य। अधुना त्वं स्वस्थौ असि, पूर्वं स्वस्थौ असि, स्वस्थः असि। अधुना त्वं स्वस्थः असि, पूर्वं त्वं रुग्णः आसीः। देखिए पीछे हमने जो वाक्य पढ़े उसको एक वचन में ही पढ़ा, एक वचन वाले को द्विवचन, उन्हीं वाक्य को एक वचन का जो वाक्य है उसको द्विवचने परिवर्तनम, द्विवचने अस्ति तर्हि बहुवचने परिवर्तनम, एक वचन द्विवचन बहुवचन एवं परिवर्तनं कृत्वा अपि अभ्यासं कुर्मः। हाँ, समीचीनम्। अग्रे कः वदति वाक्यं? भारती जाधव। आम् आचार्य। स्वागतम्।
अधुना युवां स्वस्थौ स्तः पूर्वं युवां रुग्णौ आस्तम्। एतत् वाक्यम् अनन्या महोदया उक्तवती। द्वितीयं वाक्यम् युवां मूर्खौ स्तः अधुना युवां मूर्खौ स्तः पूर्वं युवां पण्डितौ आस्तम्। एतत् वाक्यम् एकवचने अपि भवति वा? अधुना त्वम् अधुना त्वं मूर्खः असि पूर्वं त्वं मूर्खः आसि। फिर से त्वं मूर्खः असि पूर्वं मूर्खः आसि। अधुना मूर्खः असि पूर्वं पंडितः आसीः। अच्छा हाँ हाँ सॉरी सर। अधुना मूर्खौ असि पूर्वं युवां पण्डितः आसीः। अस्तु। श्रीमान अम्बरीश महोदय अष्टमं वाक्यम्। अधुना युवां सबलो स्तः पूर्वं युवां दुर्बलो आस्तम्। सुंदरं, बहु उत्तमम्। एकवचने एतत् वाक्यम् अधुना त्वं सबलः असि पूर्वं त्वं दुर्बलः आसि। दुर्बलः आसीः। सुंदरम। पहले का वाक्य है चतुर्थम वाक्यम। चतुर्थम वाक्यम पूर्णम करोति। त्वं अधुना त्वं कृशः असि पूर्वं त्वं स्थूलः आसि। द्विवचने युवां कृशौ स्तः पूर्वं युवो स्थूलो आस्तम्। पूर्वं युवां स्थूलौ आस्तम्। समीचीनम्। केतन महोदय। आचार्य स्वागतम्। अधुना आचार्य दशमं वाक्यम्। अधुना युवां युवकौ स्तः पूर्वं युवां बालौ आस्तम्। अधुना त्वं आस्तम्। आस्ताम् नहीं, आस्तम्। अधुना युवां युवकौ स्तः अधुना युवां बालौ आस्तम्। अधुना त्वं युवकः असि पूर्वं त्वं बालः आसीः। सुंदरम, बहुत। पंचमं वाक्यम। फिफ्थ वन, पांचवा। कोकिला महोदय। हाँ, केतन महोदय वदतु। अधुना त्वं भारते असि पूर्वं त्वं द्विवचने। अधुना युवां भारते, इसको वैसा ही रखना है, इसको परिवर्तन नहीं करना है। भारते स्तः पूर्वं युवां विदेशे आस्तम्। आस्तम्। सुंदर, बहुत। बहुवचने वाक्यानि। बहुवचनस्य वाक्यं बहुवचने, द्विवचने, एकवचने। जितना यहाँ दिया है उतना ही नहीं करना, उसको अपने हिसाब से वचन परिवर्तन करना है। सम्यक। कृतिका महोदय एकादशं वाक्यम्। आचार्य। यूयम् अधुना यूयम् अध्यापकः स्तः पूर्वं यूयं छात्रः आस्त। हाँ, द्विवचने। अधुना युवा अध्यापकौ
स्थः हम्म, पूर्वं युवां छात्रे आस्त। छात्रे अथवा छात्रौ छात्र क्षम्यता। एक वचन है। अधुना त्वम् अध्यापकः असि, पूर्वं त्वं छात्रः आसीः। सुंदरम, बहु उत्तम, उत्तम प्रयत्न, अभिनंदन। अच्छा, एक और चैलेंज देता हूं, इन्हीं वाक्यों को आप प्रथम पुरुष में बदल सकते हैं, त्वम के स्थान पे भवान अथवा भवती लगा करके इसी वाक्य को बहुवचनतः एक वचनम द्विवचनम परिवर्तनम अभवत संपन्न, इसी वाक्य को यदि प्रथम पुरुष में कन्वर्ट करना है कर सकते हैं। हाँ, करो। कृतिका महोदय। भवान चतुरः अस्ति, पूर्वं भवान मूर्खः आसीत। उसी वाक्य को द्विवचन में अधुना युवां चतुरः स्थः चतुरौ नहीं सम्यक् चतुरौ स्थः पूर्वं युवां मूर्खौ आस्ताम्। जी अच्छा। बहुवचन है। अधुना अधुना भवन्तः चतुराः आसन् सन्ति, पूर्वं भवन्तः मूर्खाः आसन्। सुंदर, बहुत उत्तम, उत्तम प्रयत्न। देखिए, एक दो एग्जाम्पल के तौर पे मैंने करवाया है, एक एक वाक्य करवाने जाऊंगा तो समय बहुत लंबा जाएगा, लेकिन हमारी दृष्टि केवल इतनी ही नहीं रहनी चाहिए कि जितना कहा है, और भी वाक्यों को आप परिवर्तन कर सकते हैं। अग्रे अन्यानि वाक्यानि, बहुवचन के और वाक्यों को हम यहीं पर आपके ऊपर छोड़ते हैं। सरलाः विपरीता उद्दंडाः। सरल मतलब स्वभाव से सीधे, उद्दंड शैतान तूफानी। आचार्याः शिक्षकाः, बालकाः शिशवः। अधुना यूयं देहली नगरे स्थः, पूर्वं यूयं वाराणसी नगरे आस्त। इन वाक्यों का अभ्यास स्वयं कर सकते हैं, आम अथवा न? आम आचार्य। अस्तु। अत्र एकवचनस्य एकं, द्विवचनस्य एकं, बहुवचनस्य एकं, एकमेकं वाक्यं स्वीकरोमि उत्तम पुरुषे। इन उत्तम पुरुष के वाक्य को आपको एक वचन को ही द्विवचन बहुवचन में बदलना है, फिर प्रथम पुरुष में भी बदलना है और मध्यम पुरुष में भी। कः प्रयत्नं करोति? साई महोदय करोति? अहं करोमि। करोतु। अहम् अधुना अहं वृद्धः अस्मि, पूर्वम् अहं तरुणः आसम्। अधुना आवां वृद्धौ स्वः, पूर्वम् आवां तरुणौ आस्व। सुंदर। अधुना वयं वृद्धाः स्मः, पूर्वं वयं वृद्धाः आस्म। वृद्धाः आस्म, नहीं, तरुणाः आस्म। हाँ, सुंदर, तरुणाः आस्म। बहुत उत्तम, सुंदर। मध्यम पुरुष से परिवर्तनम कह करोति? एतस्य वाक्य से इसी वाक्य को मध्यम पुरुष में बदलना है, कौन करेगा? अहं वदामि, ट्राई करो। अन्यः कोऽपि अस्ति वा? और कोई?
मैं करूँ मध्यम पुरुष इसी वाक्य को परिवर्तन, एक वचनम द्विवचनम बहुवचनम। वृद्ध और तरुण ना गुरुजी। हाँ, अधुना त्वं वृद्धः असि, पूर्व त्वं वृद्धः आसीः। पूर्वम अधुना पूर्वं त्वं वृद्धः आसीः। अधुना त्वं वृद्धः असि, अधुना वृद्धः असि तर्हि पूर्वम। अरे गुरुजी, पूर्वं त्वं तरुणः आसीः। सुंदरम। द्विवचनम बहुवचनम। अधुना युवां वृद्धौ स्तः, पूर्वं युवां तरुणौ आस्तम्। सुंदर। अधुना यूयं वृद्धाः स्त, पूर्वं यूयं तरुणाः आस्त। सुंदर, बहु उत्तम। प्रथम पुरुषे परिवर्तनं कः करोति स्वेच्छया? अहं करोमि। अन्यः कोऽपि अस्ति? किञ्चित् तिष्ठतु जागृति महोदय। अन्यः अस्ति अनिता महोदय। हर्षः, स्वागतम्। अनिता महोदय। नहीं, किससे वृद्ध का ही बोलना है? हाँ, वृद्ध का ही। भवान वृद्ध अस्ति, भवान वृद्ध नहीं, अधुना भवान वृद्ध अस्ति, पूर्वं भवान वृद्ध आसीत्। अधुना वृद्धः अस्ति, पूर्वं भवान तरुणः अस्ति। आसीत्। आगे। अधुना बहुवचन बोलना है? द्विवचनम। अच्छा। अधुना वृद्धौ स्तः, पूर्वं तरुणौ आस्ताम्। अधुना भवन्तौ वृद्धौ स्तः। वो पहले बोला था तो आपने ऐसे बोला कि अधुना तरुणः आसीत् बोले। एक वचन। अस्तु, बहुवचन वदतु। अधुना भवन्तः वृद्धाः सन्ति, पूर्वं भवन्तः तरुणाः आसन्। सुन्दर, उत्तमः प्रयत्नः, अभिनन्दनम्। अस्तु, एकं वाक्यम् इतोपि स्वीकरोमि। प्रथम पुरुषे, मध्यम पुरुषे, उत्तम पुरुषे, त्रिषु पुरुषेषु अधुना मास्तु, केवलम् उत्तम पुरुषस्य वाक्यमस्ति द्विवचनस्य। उत्तम पुरुषे एकवचने तथा बहुवचने अपि वदामः। कः प्रयत्नं करोति? चन्द्रिका महोदय। आचार्य, उत्तम पुरुष। द्वितीयं वाक्यं सप्तमं वाक्यमस्ति द्विवचने। अधुना अहम, कौन सा वाक्य बोलूं मैं? सप्तमम, 7th one। अधुना आवाम सैनिकौ स्वः, पूर्वम आवाम कृषकौ आस्व। हाँ, एक वचने। अधुना अहम सैनिको अस्मि, पूर्वम अहम तरुणः आसम्। अधुना अहम सैनिकौ स्वः। एक वचने, एक वचने सैनिकः। हाँ, पूर्णं वाक्यम्। अधुना अहम सैनिकः अस्मि, पूर्वम अहम तरुणः आसम्। बहुवचने। अधुना
अहं सैनिकाः स्मः पूर्वं अधुना वयं सैनिकाः स्मः पूर्वं वयं तरुणाः आस्म कृषकाः आस्म। सुन्दरम्, उत्तमः प्रयत्नः। पश्यन्तु, एषः अभ्यासः अस्ति। किंचित अहम प्रात्यक्षिक रूपेण कारितवान् अस्मि। एक ही अभ्यास को लेकर के एक वचनम, द्विवचनम, बहुवचनम तथा किंचित दिशा निर्देशार्थम प्रथम पुरुषे मध्यम पुरुषे अपि परिवर्तनम एतस्य अभ्यासम अहम कारितवान्। एवं अभ्यासं पूर्णं कर्तुं शक्नुवन्ति? आम् असंभवं कठिनं तु नास्ति। नास्ति। अत्र वर्गे कारयामि अथवा स्वयं कुर्वन्ति अग्रे पूर्णम् अभ्यासं? स्वयं कारयामि। सुन्दरं। तर्हि किञ्चित् अग्रे चलामः। किञ्चित् अग्रे चलामः। थोड़ा सा अभ्यास और लेते हैं आगे। अभ्यास 16 अधिकम 100। ये जो अभ्यास मैंने आपको प्रैक्टिस करवाई है वही यहाँ पर अप्लाई होगा, लेकिन कैसे है? एक वचनम अस्ति तर्हि एक वचनम, द्विवचनम अस्ति तर्हि द्विवचनम। ठीक है। एकम 16 अधिकम 100 सूचना उदाहरण अनुगुणम यथोचितं संयोजनं कृत्वा वाक्यानि लिखन्तु। यथोचितं संयोजनम, उचित संयोजन करना है। प्रथमः अस्ति वृक्षः, सामने देखिए पूर्वम कुटीरम, वृक्षः पूर्वम कुटीरम। संयोजनम सम्यक अस्ति वा? अंकुरः। तर्हि एक नंबर सामने की लाइन में सर्च कीजिए, कहां पर है? देखिए पूर्वम बालिका, पूर्वम अंकुरम अस्ति। हाँ, तर्हि वृक्षः पूर्वम अंकुरः। अधुना आसीत् आस्ताम् आसन्, आसीः आस्तम आस्त, आसम आस्व आस्म। 9 विकल्प आपके सामने है। 9 विकल्पाः सन्ति, किंतु एकः विकल्पः सत्यम्, अन्ये 8 विकल्पाः असत्यम्। कः उचितः विकल्पः? वृक्षः आसीत्। सुंदरम्। पंचमं वाक्यं सा कोमला। सा कोमला पूर्वं कठोरा आसीत्। सुंदरम्। 12 वाक्यं, 12वां वाक्य यूयं सेवापराः पूर्वं स्वार्थपराः अस्त। अस्त ही आएगा ना? आसम आएगा। त्वं यूयं सेवापराः आस्त। ठीक है, कर सकते हैं ना? इतना ही अभ्यास रखते हैं। पाठ को हम यही संपन्न करते हैं। आगे के लिए केवल आप जो है ये जंतुशाला पाठ है, इसके वाक्य है, स्वयं स्टडी करके आना, अभ्यास करके। ठीक है, इसको पढ़ना है, आपको याद नहीं करना है। अभ्यास में वर्ग में करवाऊंगा। जंतुशालायां बालकः गच्छति, जंतुशालायां मयूरः आसीत्, मयूरः आसीत्। जंतुशालायां मयूरः आसीत्। मयूरः किम् अकरोत्? मयूरः अनृत्यत्। मयूरः अनृत्यत्। जंतुशालायां सिंहः आसीत्, सिंहः गर्जति। किन्तु भूतकाले सिंहः किम् अकरोत्? सिंहः अगर्जत्। जंतुशालायां हरिणः आसीत्, सः पृष्ठ संख्या 22 अधिकम 200।
इन क्रियापदों को केवल आप पढ़ करके आना, याद करने के लिए नहीं कह रहा हूँ, इसका अभ्यास मैं आपको यहाँ करवाऊंगा वर्ग में। लेकिन द्वाविंश 222, 23, 24 और 25, ठीक है, यहाँ तक आपको इन क्रियापदों को, वाक्यों को एक बार पढ़ करके आना है, तो वर्ग में आपको समझने के लिए आसान रहेगा, सरल रहेगा। है ना? तो इन वाक्यों को आप यहाँ तक एक बार पढ़ के आना, बहुत सरल वाक्य है, समझने के लिए आसान रहेंगे, सुविधा रहेगी। लिखना नहीं है, इनको हम वर्ग में ही अभ्यास करेंगे। तो आज के वर्ग को यहीं पर हम संपन्न करते हैं। भूतकाल, क्रियापदों का वर्तमान काल होता है, क्रियापदों का भूतकाल होता है, क्रियापदों का भविष्य काल, 3 काल है। तो ये जो हम पढ़े हैं अभी वर्तमान में, हमने पढ़ा, हमने खाया, हमने पिया, हमने लिखा, हमने दिया, ये जो हम प्रयोग कर रहे हैं, मैंने दिया, तुमने दिया, आपने दिया, उसने दिया, उस बालक ने दिया, उस बालिका ने दिया, ये जो प्रयोग है वो भूतकाल के हैं। क्रिया संपन्न हो चुकी है, देने की क्रिया, खाने की क्रिया, पीने की, लिखने की, पढ़ने की। तो भूतकाल कहते हैं जो क्रिया संपन्न हो चुकी है, समाप्त हो चुकी है, उसको बताने के लिए। बालक जंतुशाला में गया, वहां उसने क्या क्या देखा, तो वो अपने बारे में बता रहा है। अहम जंतुशालाम अगच्छम, मैं जंतुशाला में गया था, वहां पर मैंने क्या देखा, तत्र मयूरः आसीत, वहां पर एक मोर था, सह अनृत्यत, उसने नृत्य किया, नृत्यति, देखिए कितना सरल है, नृत्यति, ती का जो है ई हटा दो तो त आधा रह जाएगा, नृत्यत, और पहले अ लगा दो। पठति अपठत, लिखति अलिखत, गच्छति अगच्छत, खादति अखादत, हसति अहसत। इसी चीज को माइंड में रखते हुए इन वाक्यों को केवल पढ़ना है, रीड करना है आपको। आगे अभ्यास हम वर्ग में करेंगे, ठीक है। तो भूतकाल के क्रियापद है, वर्तमान पहले हम पढ़ चुके हैं, बीच में हमने आज्ञार्थ क्रियापद पढ़े थे, और आगे आने वाले समय में भविष्य में हम भविष्य काल के क्रियापद भी पढ़ेंगे। तो पाठ को यही संपन्न करते हैं। शांति मंत्रम वदामः सम्यक उपविशामः। सर्वे म्यूट कुर्वन्तु कृपया। ओम सर्वे भवन्तु सुखिनः, ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांतिः शांतिः शांतिः। सर्वेभ्यो नमः। सभी को सादर नमस्ते। नमो नमः आचार्य। धन्यवाद आचार्य। नमो नमः आचार्य। धन्यवाद आचार्य। नमो नमः आचार्य। नमो नमः। नमो नमः। विधानम रिकॉर्डिंग बंद। नमो नमः।